श्रीदुर्गायै नमः श्रीदुर्गाष्टोत्तरशतनामस्तोत्रम् ईश्वर उवाच शतनामप्रवक्ष्यामि शृणुस्व कमलानने यस्य प्रसादमात्रेण प्रीता भवेत् सती ॐ सतीशादवी भवप्रीता भवानी भवमोचनी चाद्या त्रिनेत्राशूलधारिणी पिनाकधारिणी चित्रा चण्डघण्टामहातपः मनोबुद्धिरहङ्कारा चित्तरूपा चिता चितिः सर्वमन्त्रमयी सत्ता सत्यानन्दस्वरूपिणी अनन्ताभाविनी भाव्या भव्या भव्या सदागते शाम्भवी माता च चिन्तारत्नप्रिया सदा सर्वविद्या दक्षकन्या दक्षयज्ञविनाशिनी वर्णा च पट्टाम्बर पाटला पाटला परिधाना कलमञ्जिरञ्जिनी अमे विक्रमा क्रूरा, सुन्दरी सुरसुन्दरी वन्दुर्गा च मातङ्गी मतङ्गमुनिपूजिता ब्राह्मी माहेश्वरी चैन्द्री कौमारी वैष्णवी तथा चामुण्डा चैव वाराही लक्ष्मीश्च पुरुषाकृतिः विमलोत्कर्षिणी ज्ञाना क्रियानित्या च बुद्धिदा बहुला बहुलप्रेमा शर्ववाहनवाहना निशुम्बशुम्बहननी महिषासुरमर्दिनि मधुकैटवहन्त्री च चण्डमुण्डविनाशिनी शर्वासुरविनाशा च सर्वदानवघातिनी सर्वशास्त्रमयी शत्या सर्वास्त्रधारिणी तथा अनेकशस्त्रहस्ता च अनेकास्त्रस्य धारिणी कुमारी चैककन्या च कैशौरीयुवतीयतिः अप्रौढा चैव प्रौढा च वृद्धमाता बलप्रदा महोदरी मुक्तकेशी घोररूपा महाबला अग्निज्वाला रौद्रमुखी कालरात्रिस्तपस्विनी नारायणी भद्रकाली विष्णुमाया जलोदरी, शिवदूती च अनन्ता परमेश्वरी कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी य इदं प्रपटे नित्यं दुर्गानां शताष्टकं नाशाद्यं विद्यते देवी त्रिषु लोकेषु पार्वती धनं धान्यं सुतं जायाम् हयम् हस्तिनमेव च चतुर्वर्गं तथा चान्ते लभेन्मुक्तिं च शाश्वतिं कुमारीपूजयित्वा तु ध्यात्वा देवीं सुरेश्वरीं पूजयेत्पर्या भक्त्या पटेन्नामशताष्टकं तस्य सिद्धिर्भवेद्देवी राजानो राजानोदासतां यान्ति राजश्रियमवाप्नुयात् गोरोचनालक्तकङ्कुमेन सिन्दूरकर्पूरमधुत्रयेण विलिख्ययन्त्रं विधिना सदा धार्यते पुरारिः भौमावास्यानिशामग्रे चन्द्रे सद्भिषां गते विलिख्य परपटे स्तोत्रं स सम्पदां पदम् ईश्वर उवाच शतनाम प्रवक्ष्यामि शृणुषु कमलानने यस्य प्रसादमात्रेण प्रीता भवेश्यती ॐ सती साधवी भवप्रीता भवानी भवमोचनी आर्या दुर्गा जयाचाद्य त्रिनेत्राशूलधारिणी पिनाकधारिणी चित्रा चण्डघण्टामहातपः मनोबुद्धिरहङ्कार चित्तरूपाचितां चितिः सर्वमन्त्रमयी सत्य सत्यानन्दस्वरूपिणी अनन्ताभाविनी भाव्या भव्या भव्या हे, सदा गतिः शाम्भवी देवमाता रत्नप्रिया सदा सर्वविद्या दक्षकन्या दक्षयज्ञविनाशिनी अपर्णानेकवर्णा च पाटलावती पाटला पट्टाम्बरपरिधाना कलमञ्जिरञ्जिनी अमे विक्रमाक्रोरा सुन्दरी सुरसुन्दरी वन्धुर्गा च मातङ्गी मतङ्गमुनिपूजिता माहेश्वरी चैन्द्रे कौमारी वैष्णवी तथा चामुण्डा चैव लक्ष्मीश्च पुरुषाकृतिः विमलोत्कर्षिणी ज्ञाना क्रियानित्या च बुद्धिदा बहुला बहुलप्रेमा शर्ववाहनवाहना निशुम्बशुम्बहननी महिषाशुरमर्दिनी मधुकैटवहन्त्री च चण्डमुण्डविनाशिनी सर्वासुर्विनाशा सर्वदानवघातिनी सर्वदानवघातिनी सर्वशास्त्रमयीशत्या सर्वास्त्रधारिणी तथा अनेकशस्त्रहस्ता च अनेकास्त्रस्य धारिणी कुमारी चैककन्या च कैशोरीयुवतीयतिः अप्रौढा चैव प्रौढा च वृद्धमाता बलप्रदा महोदरी मुक्तकेशी घोररूपा महाबला अग्निज्वाला रोद्रमुखी कालरात्रिस्तपस्विनी नारायणी भद्रकाली विष्णुमाया जलोदरी शिवदूती शिवदूतीकराली च अनन्ता परमेश्वरी कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी य इदं प्रपठे नित्यं दुर्गानां शताष्टकं नाशाद्यं विद्यते देवी त्रेषु लोकेषु पार्वती धनं धान्यं सुतं जायां हयं हस्तिनमेव चतुर्वर्गं तथा चान्ते लभेन्मुक्तिं च शाश्वतिं कुमारीं पूजयित्वा तु ध्यात्वा देवीं सुरेश्वरीम् परया भक्त्या पठेन्नाम शटाष्टकं तस्य सिद्धिर्भवेद्देवी शर्वैः सुरवरैरपि राजा यान्ति राजस्त्रियमवाप्नुयात् गोरोचनालक्तकककङ्कुमेन सिन्दूरकर्पोरमधोत्रयेण विलेख्ययन्त्रं विधिना विधज्ञो भवेत् सदा धारयते पुरारिः भौमा वाश्यानि सामग्रे चन्द्रे षद्भिषां गते विलिख्य प्रवटे स्तोत्रं स भवेत् सम्पदां पदम् इति दुर्गाष्टोत्तरशतनाम स्तोत्रम् सम्पूर्णम्